नमस्ते वार्ता संस्कृतं प्रति स्वागतम्। एमत्र नित्य आदौ प्रमुखवार्ताः। भारतविरुद्ध मिथ्याबोधनेन कैनडा जस्टिन ट्रूडो प्रति स्वीयदले च विरोधः। लक्ष्यं खालिस्ताने उद्घूर्णतावादीनाम् अनुकूलता इति आरोपणम्। आतङ्कवादस्य प्रोत्साहनाय उत्तरं प्रदास्यतीति भारतम्। कैनेडियन् नयतन्त्रप्रतिनिधीन् भारतात् बहिष्करोत्। पाकिस्ताने SCO राष्ट्रसमावेशस्य पूर्वसिद्धताकाले आतङ्काक्रमणं प्रवृत्तम्। 4 रक्षकाः निहताः अभवन्। सुरक्षाविन्यासे व्यतिक्रमः। कण्णूर ADM नवीन बाबोः आत्महत्यायां प्रतिषेधं शक्तम्। युवजनसङ्घटना प्रतिषेधे संघर्षं। कार्यक्रमवेलायां नवीनम् अवमानितां जनपद पंचायत अध्यक्षां PP दिव्यां बहिष्करोति CPM कण्णूर नेतृत्वम्। अभियोगं स्वीकुर्यात् इति के सुरेन्द्रः। अन्वेषणम् आवश्यमिति CPM पत्तनंतिट्ट जनपद समिति। वार्ताः विस्तरेण। आतङ्कता प्रवर्तनाय प्रतिमित्प्रदानेन एकाकी जायते जस्टिन ट्रूडो। कैनडायां धर्ममतकोशस्य संरक्षणाय खालिस्तानवादिभ्यः अनुकूलता प्रदानं कैनेडियन् प्रजाः अनङ्गीक्रियन्ते। दायित्वरहितप्रशासनं करोति जस्टिन ट्रूडो इति प्रजाः आरोपयन्ति। जस्टिन ट्रूडो विरुद्ध रूक्षविमर्शनम्। राष्ट्रसुरक्षां विगणय उद्घूर्णतावादिभ्यः अवष्टम्भं प्रदाति ट्रूडो इत्यस्ति आरोपणम्। सर्वकारं नैच्छतीति साक्षात् वदति कैनेडियन् माध्यमप्रवर्तकः। लिबरल दलस्य नयम् आतङ्कतावादं दृढयति। धार्मिकमतकोशराष्ट्रियम् आचरति दलम्। खालिस्तानवादिभ्यः प्रतिमित् प्रदाति। निज्जारस्य निधने भारतस्य गूढचिन्तनं वर्तते इति व्याख्यानं धार्मिकमतकोशस्य रक्षणाय भवतीति प्रजाः स्पष्टयन्ति। वार्तादलं जनम्। इरानस्य आणवनिलयाः तैलशेखराः च आक्रमणात् निवारिताः करोति इति नयम् अमेरिकां निबोधयति इस्रायेल्। समये एव लेबनन् सीमायाम् इस्रायेलं विरुद्ध्य कठिनतरम् आक्रमणं करोति हिज्बुल्ला। लेबनन् राष्ट्रे इस्रायेल् कृते आक्रमणे 21 जनाः निहताः सन्ति। सीमाप्रदेशस्थान् इस्रायेल् सैनिकान् लक्ष्यीकृत्य आसीत् आक्रमणं प्रवृत्तम्। शक्तम् आक्रमणम् अकरोत् इति हिज्बुल्ला व्यक्तयेत्। इस्रायेल पक्षात् प्रत्याक्रमणं प्रवृत्तम्। लेबनन् राष्ट्रे प्रवृत्ते आक्रमणे 21 पर्यन्ताः निहताः सन्ति इति सूचना वर्तते। 6 परीक्षिताः अभवन्। साहचर्येऽस्मिन् इरान् राष्ट्रस्य आणवनिलयाः तैलशेखराः च आक्रमणात् निवारिताः भवन्ति इति बेञ्जमिन् नेतन्याहु अमेरिकां निबोधयेत्। पूर्वं जो बैडेन साकं प्रवृत्तायां चर्चायां च इस्रायेल् विषयमं व्यक्तयेत्। लेबनन् राष्ट्रे UN शान्तिसेनां प्रति आक्रमणम् अकरोत् इति आरोपणं बेञ्जमिन् नेतन्याहु निराकरोत्। अमेरिकायै प्रदत्तवाग्दानम् आवर्तयति इत्यतः इरान् राष्ट्रोपरि आक्रमणं भवति इति सूचना जाता। गासायां लेबनन् राष्ट्रे च 30-उत्तर-200 केन्द्रेषु आक्रमणम् अकरोत् इति इस्रायेल् प्रतिरोधसेना विज्ञापयति। वार्तादलं जनम्। पाकिस्ताने कर्कशसुरक्षां भिद्य आतङ्काक्रमणं प्रवृत्तम्। आक्रमणे 4 रक्षकोद्योगस्ताः निहताः अभवन्। बन्नू नगरे आसीत् आक्रमणं प्रवृत्तम्। महाराष्ट्र झारखण्ड राज्ययोः विधानसभा निर्वाचनं प्रख्यापितम्। महाराष्ट्रायां मताङ्कनम् एकघट्टेन भविष्यति। नवम्बर् 20 दिनाङ्के मताङ्कनं भविष्यति। झारखण्ड राज्ये घट्टद्वयेन निर्वाचनं भविष्यति। आद्यघट्टं 13 दिनाङ्के तथा द्वितीयघट्टं 20 दिनाङ्के च प्रचलिष्यताम्। मतगणना तु 23 दिनाङ्के करिष्यति। साहचर्येऽस्मिन् केरलराज्ये उपनिर्वाचनं प्रख्यापितं जातम्। वयनाड पालक्काड चेलक्कर मण्डलेषु नवम्बर् 13 दिनाङ्के मताङ्कनं भविष्यति। झारखण्ड राज्ये भारतीय जनतादलम् अधिकारे समायातिष्यति इति BJP राज्यवक्ता प्रदुल् शाडियौ प्रास्तौत। झारखण्ड मुक्तिमोर्चायाः दुःशासनं व्यतिक्रमः च समाप्तिं याति। भारतीय जनतादलाय जनानां मध्ये स्वाधीनता वर्तते। सोरन् परिवारस्य शासनं भविष्यत् निर्वाचनेन समाप्यते इति प्रदुल् शा अवोचत्।
लेकिन झारखंड मुक्ति मोर्चा किस तरीके से घबरा गया है कि उसने ऑफिशियली पोस्ट किया कि साहब ये मर्डर ऑफ डेमोक्रेसी, ये समय से पहले चुनाव करा रहे हैं। ये सब डर इनका सर चढ़कर बोल रहा है। इनके कुशासन, भ्रष्टाचार, मिस गवर्नेंस और लूट खसोट के राज का अंत होने वाला है। और जिस तरीके से भारतीय जनता पार्टी को अपार सफलता मिल रही है अपने जो पंचप्रण की घोषणा के बाद, जो हमारा मैनिफेस्टो का पहला हिस्सा था, उसे ये क्लियर हो गया है कि हेमंत सोरेन डायनेस्टी के अंतिम युवराज साबित होंगे और झारखंड मुक्ति मोर्चा की करारी हार होगी। हम पूरे तरीके से चुनाव के लिए तैयार हैं, लेकिन देखिए चुनाव के लिए वो लोग तैयार नहीं है जिन्हें हार का डर सता रहा है और वो बहाने बना रहे हैं। ഭാരതെ ഖിലാഫത്ത് സ്ഥാപനായ ഹിസ്ബുത്ത് തഹ്രീർ ആശയ പ്രചാരണം ആയുധ പരിശീലനം ച അക്രോത് ഇതി ദേശീയ അന്വേഷണ സംസ്ഥ ജിഹാദ് द्वारा സർവകാരം വ്യതിക്രമയിതും പദ്ധതി ആവിഷ്കൃത ലക്ഷ്യപൂർത്തയെ പാകിസ്ഥാൻ സൈന്യസ്യ സഹായം സ്वीकरोद विविध राज्येभ्यः युवकानाम् आयोजनं प्रवृत्तं 24-द्विसहस्रतम जूलै मासे पञ्जीकृत अभियोगस्य प्रतिवेदने आसीत् विषयममुं NIA व्यक्तयति। गणतंत्र प्रशासनं निर्वाचनक्रमाः च इस्लामिक विरुद्धमिति आशय प्रचारणेन प्रशासन व्यतिक्रमाय तमिळ्नाडु केन्द्रीकृत्य प्रवर्तित हिस्बुत् तह्रीर् गूढचिन्तनम् अकरोत् इति देशीय अन्वेषण संस्था व्यक्तयत्। इस्लामिक आशय प्रचारणेन भारत विरुद्ध प्रवर्तनाय युवकानां संघः रूपीकृतः। जिहाद् द्वारा सर्वकारं व्यतिक्रामयितुम् आह्वानम् आयुध परिशीलन शिबिरं च प्रचलत्। अस्मिन् वर्षे जूलै मासे चेन्नई नगर रक्षकगणात् स्वीकृत अभियोग संबंधी प्रतिवेदने विषयममुं प्रतिवेदयति देशीय अन्वेषण संस्था। तमिळ्नाडु, केरल, कर्णाटक राज्येभ्यः युवकान् आयोजयत् उद्गुर्नता संघटना इत्यस्ति वृत्तान्तः। अभियोगे दिनेभ्यः पूर्वं निबद्धं फैसुल् रहमानं प्रश्नकरणम् अकरोत्। एवं अन्वेषण संस्थायै विशदांशाः अवाप्नोत्। सामाजिक माध्यमेषु आशय प्रचारणाय प्रत्येक संघं रूपीकरोत्। घटनायाम् अन्वेषणं प्रचलति। आद्यं कश्मीरस्य स्वतन्त्रता निमित्तं परं सर्वकारस्य व्यतिक्रमाय च सायुध संघर्षाय गूढचिन्तनम् अकरोत् हिस्ब उत् तह्रीर्। संघटनायाः लक्ष्यपूर्तये पाकिस्तान सैन्यस्य उद्गुर्नता गणानां च साहाय्यम् अवाप्तमिति अन्वेषण संस्था निरीक्षयत्। IS प्रभृत्यैः उद्गुर्नतागणैः निबद्धाः सन्तीति प्रमाणिते साहचर्ये अस्मिन् मासे 10 दिनाङ्के हिस्ब उत् तह्रीर् संघटनम् उद्गुर्नता संघटने विख्याप्य निरोधयत् केन्द्रगृहमन्त्रालयम्। वार्तादलं जनम्। चराई मुनम्बं तटप्रदेशे भूमिं प्रति वक्फ संस्था अधिकारवादमुन्नीते प्रदेशे प्रादेशिकाः प्रजाः निराहारसमरम् आरम्भत। मुनम्बं वेलाङ्गण्णि ईसवीय देवालय परिसरे अस्ति समरम्। समराय अवष्टम्भं प्रख्यापयत् हिन्दु ऐक्यवेदी प्रभृतयः संघटनाः। केरल राज्ये समुद्रतटवासिनां नैजभूमिं स्वायत्तीकरणाय प्रयतते वक्फ संस्था। स्वीय अधिवास भूमिरक्षणाय निराहारसमरं प्रविष्टवन्तः तटप्रदेशवासिनः। वक्फ नियमस्य भेदगति करणीया। अधिनिवेशकाराः न सन्ति, भूम्याः अधिकारिणः एवेति ख्यापयन्ति एते। समराय अवष्टम्भं प्रख्यापयत् हिन्दु ऐक्यवेदी। मुनम्बं तटप्रदेशे मानवाधिकार लङ्घनं प्रचलति। समरकर्तृभिः साकं सहयोगं संघटनानां दायित्वं भवति इति हिन्दु ऐक्यवेदी राज्याध्यक्षः RV बाबू व्यक्तयत्। वक्फ संस्था अधिकारम् उन्नायत् इत्यतः 600-मिताः परिवाराः अभयविहीनाः भवन्ति। सर्वकारीय भूमिं मन्दिराणां भूमिं च अधीनयन् वक्फ संस्थायाः स्वाभाविक प्रयत्नमेव मुनम्बं चराई मेखलायां प्रवृत्तम्। भूमिविवादे तटप्रदेशस्थेभ्यः धीवरेभ्यः अनुकूलनिर्णयस्वीकृतिपर्यन्तं समरं भवति। वार्तादलं जनम्। कर्मात् विरामाय 7 मासाः अवशिष्टे साहचर्ये पञ्चायत् अध्यक्ष अवमानयत् इत्यतः आत्माहुतिमकरोत् कण्णूर् ADM नवीन् बाबू। उद्योगस्थस्य आत्महत्यायां जनपदे प्रतिषेधं शक्तं वर्तते। युवजनसङ्घटना प्रतिषेधे संघर्षो जातः। कार्यक्रमवेलायां नवीनम् अवमानितां जनपद पञ्चायत् अध्यक्षां PP दिव्यां बहिष्करोति CPM कण्णूर् नेतृत्वं। दिव्यां प्रति अभियोगं स्वीकुर्यात् इति K सुरेन्द्रः उन्नायत्। अन्वेषणम् आवश्यमिति CPM पत्तनंतिट्ट जनपद समिति स्पष्टयति। मानसिक उत्कोच स्वीकृति आरोपणे एक्सलोजिक यन्त्रागारेण निबद्धान् अधिकान् यन्त्रागारान् प्रति SFIO अन्वेषणं व्याप्यते।
मुख्यमन्त्रिणः पुत्र्याः वीणा तैकण्डी इत्यस्याः अधीशत्वे वर्तमाने एक्सलोजिकाय धनार्पणं कृतेभ्यः 12 यन्त्रागारेभ्यः SFIO सूचनापत्रं प्रैषयन् उत्तरप्रधानाय विमुखाः शालाः केन्द्रीकृत्य अन्वेषणं प्रचलति। गत मार्च मासे आसीत् यात्रागारेभ्यः सूचनापत्रं प्रैषयेत्। वर्क ऑर्डर इन्वॉइस इत्येतौ उपस्थापनाय आसीत् निर्देशम्। CMRL तथा एक्सालोजिक संस्थाभ्यां बृहत्तमार्थिक साമ്പത്തികक्रमाः आचरितेभ्यः केरलराज्यस्थेभ्यः 12 यन्त्रागारेभ्यः आसीत् सूचनापत्राणि अवाप्नुवान्। किन्तु समयपरिधिपरं च नैकाः शालाः उत्तरं नोपदत्ताः सन्ति। यन्त्रशालाः किं सेवनं स्वीकृत्य धनार्पणम् अकरोत्। एवं धनप्रदानं कृतेषु व्याजयन्त्रागाराः सन्ति वा अस्ति चेत् को नियन्त्रणं करोति इत्यादि विषयेषु अन्वेषणं प्रचलति। एक्सालोजिक प्रमाणानि संशोधनावेलायाम् आसीत् अनेकैः यन्त्रागारैः आर्थिकक्रमाः व्यक्तयेत्। प्रारम्भकाले नष्टभूता एक्सालोजिक IT सोल्यूशन्स् शाला 16-द्विसहस्रे तथा 17-द्विसहस्रे वर्षे च बृहदीलाभगणनाम् अवाप्तेति प्रमाणानि सन्ति। वार्ता संस्कृतमत्र सम्पद्यते। अग्रिमवार्ता संस्कृतं श्वः सायं 5:05 अधिकवार्तानां दृश्यानां कृते जनम tv.com सन्दृश्यतां। शुभं भूयात्।